ॐ श्री महागणपतये नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। श्री सूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजस्रजटां चन्द्रां हिरण्मयी लक्ष्मी जातवेतो महावग ताम आवग जातवेतो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्तेयं कामश्वं पुरुषानगम् अश्वपूर्वामृतमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीमान् देवी दुसदाम् कांसोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेतितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्य लक्ष्मीमेनश्य तां त्वाप्रिणे आदित्यवर्णे तपसोऽति जातो वनस्पतिस्तव वृक्षोत्तबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाच्च माया अलक्ष्मीः उवैतु मां देवसख कीर्तिश्च मनिना सख प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे श्रुद्विपासामलां ज्येष्ठामलक्ष्मीनाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुत्तमे गृहात् गन्धद्वारां पुराधश्चां नित्यपुष्टां करीषिणीम् ईश्वरि गुं सर्वभूतानां तामिवोपह्वये श्रियम् मनसः काममापूतिं वाच सत्यमशीमहि पशूनां रूपमन्नस्य महिषिश्रयता यशः कर्तमेन प्रजा भूता महि सम्भव कर्तम श्रियवासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवसने गृहे निच देवीं मातरकुशियवासय मे कुले आत्रां पुष्करिणीं पुष्टिं सुवर्णा आप्ये ममालिनीं सूर्यां हिरण्मयी लक्ष्मी जातवेतो महावग आत्राय करिणीं यस्यं पिङ्गला पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मी जातवेतो महावग ताम आवग जातवेतो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽश्वा विन्तेयं पुरुषानकम् देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।